गणापतये नमः समानाय नित्याननां पतये नमो नमः प्रभुभाय निशङ्करे सेनानां पतये नमो नमो शङ्करे श्रीमते अस्कराणां पतये नमो नमो पञ्चमे परिपञ्चमे स्वायोनां पतये नमो नमो नित्यवे परिसरायारण्यानां पतये नमो नमस्त्रकाभ्यो जगाकुंसभ्यो विष्णुतां पतये नमो नमो श्रीमद्भ्यो लक्ष्मञ्जरभ्यप्रपञ्चानां पतये नमो नमो विष्णुषणे गिरिजनाय कुलञ्जानां पतये नमो नमः शुभभ्यो धन्वाभ्यश्च वो नमो नमः धन्वाने प्रतिपदानेभ्यश्च वो नमो नमः यश्चभ्यो विजयभ्यश्च वो नमो नमो स्वस्भ्यश्च वो नमो नमः श्रीनेभ्यश्च जानेभ्यश्च वो नमो नमः समभ्यो जाग्रभ्यश्च वो नमो नमः स्थिभ्यो धामभ्यश्च वो नमो नमः नमो नमो पुष्पेभ्यो उत्सवलेभ्यश्च वो नमो नमो प्रातेभ्यो प्रातपतिभ्यश्च वो नमो नमो गणेभ्यो गणपतिभ्यश्च वो नमो व्योमेभ्यो विश्वरूपेभ्यश्च वो नमो नमो आद्यासुरेभ्यश्च वो नमो नमो ऋतिभ्यो ऋतेभ्यश्च वो नमो नमो ऋतेभ्यो ऋतपतिभ्यश्च वो नमो नमः सेनानिभ्यश्च वो नमो नमः क्षत्रियभ्यश्च वो नमो नमः क्षत्रो ऋतकालेभ्यश्च वो नमो नमः कुलालेभ्यः कर्मालेभ्यश्च वो नमो नमः पुञ्जिष्टेभ्यो निषादेभ्यश्च वो नमो नमः भ्यो लन्मगभ्यश्च वो नमो नमो हृदयभ्यश्च हृदयभ्यश्च वो नमो नमः श्रव्यश्च वाणिभ्यश्च वो नमः राय चन्द्राय नमः शर्वाय नमः नमो नीलग्रीवाय चन्द्रघण्टाय नमः प्रपञ्चमे सत्यप्रकेशाय नमः सहस्राक्षाय च शरदङ्गे नमो गिरिशाय च नमः नमो मेरुत्तमाय च सुमते नमो ह्रस्वाय च वामनाय च नमो ब्रह्मे नमर्षीयसे च नमो वृद्धाय च संवृद्धने च नमो अग्र्याय च प्रथमाय च नमः शिवे च अधिराय च नमः शीघ्रियाय च शीघ्राय च नमः ओम्याय च वसन्याय च नमः षोडस्याय च द्वेभ्याय च ज्येष्ठाय च कनिष्ठाय च नमः पूर्वजाय च परजाय च नमो मध्यमाय च अपगल्भाय च नमो जगन्याय च पत्न्याय च नमः स्तोभ्याय च प्रतिधर्याय च नमो याम्याय च क्षेम्याय च नमो उर्वर्याय च कल्याय च नमः स्तोभ्याय च धान्याय च नमो वन्याय च कक्ष्याय च नमः श्रवाय च प्रतिश्रवाय च नमः आशुतेनाय च चतुर्थाय च नमः शूराय च विन्दते च नमो वर्मिणे च वरोधिने च नमो विल्मिने च कवचिने च नमः श्रुताय च श्रुतसेनाय च